श्रीसिद्धिविनायकाय नमः। अथ श्री एकादशमुखी हनुमत् कवचम् विनियोगः। ॐ अस्य श्री एकादशवक्त्र हनुमत् कवचमाला मन्त्रस्य वीररामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीमहावीर हनुमान् रुद्रो देवता, ह्रीं बीजं, ह्रौं शक्तिः, स्फीं कीलकं, सर्वदूतस्तम्भनार्थं, जिह्वाकीलनार्थं, मोहनार्थं, राजमुखी देवतावस्यार्थं, ब्रह्मराक्षस शाकिनी डाकिनी भूतप्रेतादि बाधापरिहारार्थं श्री हनुमत् दिव्यकवचाख्य माला मंत्र जपे विनियोगः। ॐ ह्रौं आञ्जनेयाय अङ्गुष्ठाभ्यां नमः। ॐ स्फीं रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ स्फीं वायुपुत्राय मध्यमाभ्यां नमः। ॐ स्फीं अञ्जनीगर्भाय अनामिकाभ्यां नमः। ॐ स्फीं रामदूताय कनिष्ठिकाभ्यां नमः। ॐ ह्रौं ब्रह्मास्त्रादिनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ ह्रौं आञ्जनेयाय हृदयाय नमः। ॐ स्फीं रुद्रमूर्तये शिरसे स्वाहा। ॐ स्फीं वायुपुत्राय शिखायै वषट्। ॐ ह्रौं अञ्जनीगर्भाय कवचाय हुम्। ॐ स्फीं रामदूताय नेत्रत्रयाय वषट्। ॐ ह्रौं ब्रह्मास्त्रादिनिवारणाय अस्त्राय फट्। अथ ध्यान। ॐ ध्यायेद्रणे हनुमन्तम् एकादशमुखाम्बुजं, ध्यायेत्तं रावणोपेतं दशबाहुं त्रिलोचनं, हाहाकारैः सदर्पैश्च कम्पयन्तं जगत्त्रयं, ब्रह्मादिवन्दितं देवं कपिकोटिसमन्वितं, एवं ध्यात्वा जपेद्देवी कवचं परमाद्भुतं। दिग्बन्धाः। ॐ इन्द्रदिग्भागे गजारूढ हनुमते ब्रह्मास्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अग्निदिग्भागे मेषारूढ हनुमते अस्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ यमदिग्भागे महिषारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ निरृतिदिग्भागे नरारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वरुणदिग्भागे मकरारूढ हनुमते प्राणशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वायुदिग्भागे मृगारूढ हनुमते अंकुशशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ कुबेरदिग्भागे अश्वारूढ हनुमते गदाशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ ईशानदिग्भागे राक्षसारूढ हनुमते पर्वतशक्तिसहिताय। चौरव्याघ्र पिशाच ब्रह्म राक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अंतरिक्ष दिग्भागे वर्तुल हनुमते मुद्गर शक्ति सहिताय चौरव्याघ्र पिशाच ब्रह्म राक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ भूमि दिग्भागे वृश्चिकारूढ़ हनुमते वज्रशक्ति सहिताय चौरव्याघ्र पिशाच ब्रह्म राक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वज्रमण्डले हंसारूढ़ हनुमते वज्रशक्ति सहिताय चौरव्याघ्र पिशाच ब्रह्म राक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। मालामन्त्रः ॐ ह्रीं ईं यं प्रचण्ड पराक्रमाय एकादशमुख हनुमते हंसयतिबन्ध मतिबन्ध वाग्बन्ध भैरुण्डबन्ध भूतबन्ध प्रेतबन्ध पिशाचबन्ध ज्वरबन्ध शूलबन्ध सर्वदेवताबन्ध रागबन्ध मुखबन्ध राजसभाबन्ध घोरवीरप्रताप रौद्रभीषण हनुमद्वज्रद्रंष्टाननाय वज्रकुण्डल कौपीन तुलसीवन मालाधराय सर्वग्रहोच्चाटनोच्चाटनाय ब्रह्म राक्षस समूहोच्चाटनाय ज्वरसमूहोच्चाटनाय राजसमूहोच्चाटनाय चौरसमूहोच्चाटनाय शत्रुसमूहोच्चाटनाय दुष्टसमूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वीर हनुमते नमः। ॐ नमो भगवते वीर हनुमते पीताम्बरधराय कर्णकुण्डलाद्या भरणालङ्कृतभूषणाय किरीटबिल्ववन मालाविभूषिताय कनकयज्ञोपवीतिने कौपीनकटिसूत्रविराजिताय श्रीवीर रामचन्द्र मनोभिलषिताय लङ्कादिदहनकारणाय घनकुलगिरिवज्रदण्डाय अक्षकुमारसंहारकारणाय ॐ यं ॐ नमो भगवते रामदूताय फट् स्वाहा। ॐ ऐं ह्रीं ह्रौं हनुमते सीतारामदूताय सहस्रमुख राजविध्वंसकाय अंजनी गर्भसंभूताय शाकिनी डाकिनी विध्वंसनाय किलिकिलि चूचूकारेण विभीषणाय वीर हनुमद्देवाय ॐ ह्रीं श्रीं ह्रौं ह्रां फट् स्वाहा। ॐ श्री वीर हनुमते हौं ह्रूं फट् स्वाहा। ॐ श्री वीर हनुमते स्फ्रूं ह्रूं फट् स्वाहा। ॐ श्री वीर हनुमते ह्रौं ह्रूं फट् स्वाहा। ॐ श्री वीर हनुमते स्फ्रूं फट् स्वाहा। ॐ ह्रां श्री वीर हनुमते ह्रौं हूं फट् स्वाहा। ॐ श्री वीर हनुमते ह्रैं हूं फट् स्वाहा। ॐ ह्रां पूर्वमुखे वानरमुख हनुमते लं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ आग्नेयमुखे मत्स्यमुख हनुमते रं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ दक्षिणमुखे कूर्ममुख हनुमते मम सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ नैऋतिमुखे वराहमुख हनुमते क्षं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ पश्चिममुखे नारसिंहमुख हनुमते वं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ वायव्यमुखे गरुडमुख हनुमते यं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ उत्तरमुखे शरभमुख हनुमते सं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ ईशानमुखे वृषभमुख हनुमते हुं आं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ ऊर्ध्वमुखे ज्वालामुख हनुमते आं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ अधोमुखे मार्जारमुख हनुमते ह्रीं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ सर्वत्र जगन्मुखे हनुमते स्फ्रूं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ श्री सीताराम पादुकाधराय महावीराय वायुपुत्राय कनिष्ठाय ब्रह्मनिष्ठाय एकादशरुद्रमूर्तये महाबलपराक्रमाय भानुमण्डलग्रसनग्रहाय चतुर्मुखवरप्रसादाय महाभयरक्षकाय यं हौं ॐ हस्फे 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 श्रीवीर हनुमते नमः। एकादशवीर हनुमन् मां रक्ष रक्ष, शान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु, महारोग्यं कुरु कुरु, अभयं कुरु कुरु, अविघ्नं कुरु कुरु, महाविजयं कुरु कुरु, सौभाग्यं कुरु कुरु, सर्वत्र विजयं कुरु कुरु, महालक्ष्मीं देहि हुं फट् स्वाहा। इत्येतत् कवचं दिव्यं शिवेन परिकीर्तितं यः पठेत् प्रयतो भूत्वा सर्वान् कामान् वाप्नुयात्। द्विकालमेककालं वा त्रिवारं यः पठेन्नरः रोगान् पुनः क्षणात् जित्वा स पुमान् लभते श्रियं। मध्याह्ने च जले स्थित्वा चतुर्वारं पठेद्यदि क्षयापस्मारकुष्ठादि तापत्रयनिवारणं। यः पठेत् कवचं दिव्यं हनुमध्यानतत्परः त्रिः सकृद्वा यथा ज्ञानं सोऽपि पुण्यवतां वरः। देवमभ्यर्च विधिवत् पुरश्चर्यां समारभेत्। 1100 जाप्यं दशांशहवनादिकं यः करोति नरो भक्त्या कवचस्य समादरं ततः सिद्धिर्भवेत् तस्य परिचर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रे प्रजायते। ब्रह्महत्यादिपापेभ्यो मुच्यते नात्र संशयः। श्री एकादशमुखी हनुमत् देवार्पणमस्तु। ॐ ध्यायेद्रणे हनुमन्तम् एकादशमुखाम्बुजं ध्यायेत्तं रावणोपेतं दशबाहुं त्रिलोचनं हाहाकारैः सदर्पैश्च कम्पयन्तं जगत्त्रयं ब्रह्मादिवन्दितं देवं कपिकोटिसमन्वितम्। एवं ध्यात्वा जपेद्देवी कवचं परमाद्भुतं। दिग्बन्धाः ॐ इन्द्रदिग्भागे गजारूढ हनुमते ब्रह्मास्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अग्निदिग्भागे मेषारूढ हनुमते अस्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ यमदिग्भागे महिषारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ निरृतिदिग्भागे नरारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वरुणदिग्भागे मकरारूढ हनुमते प्राणशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वायुदिग्भागे मृगारूढ हनुमते अंकुशशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ कुबेरदिग्भागे अश्वारूढ हनुमते गदाशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ ईशानदिग्भागे राक्षसारूढ हनुमते पर्वतशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अन्तरिक्षदिग्भागे वर्तुल हनुमते मुद्गरशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ भूमिदिग्भागे वृश्चिकारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वज्रमण्डले हंसारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। मालामन्त्रः। ॐ ह्रीं ईं यं प्रचण्डपराक्रमाय एकादशमुख हनुमते हंसयतिबन्ध मतिबन्ध वाग्बन्ध भैरुण्डबन्ध भूतबन्ध प्रेतबन्ध पिशाचबन्ध ज्वरबन्ध शूलबन्ध सर्वदेवताबन्ध रागबन्ध मुखबन्ध राजसभाबन्ध घोरवीरप्रताप रौद्रभीषण हनुमद्वज्रद्रंष्टाननाय वज्रकुण्डल कौपीन तुलसीवन मालाधराय सर्वग्रहोच्चाटनोच्चाटनाय ब्रह्मराक्षसमूहोच्चाटनाय ज्वरसमूहोच्चाटनाय राजसमूहोच्चाटनाय चौरसमूहोच्चाटनाय शत्रुसमूहोच्चाटनाय दुष्टसमूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वीरहनुमते नमः। ॐ नमो भगवते वीरहनुमते पीताम्बरधराय कर्णकुण्डलाद्या भरणालङ्कृतभूषणाय किरीटबिल्ववन मालाविभूषिताय कनकयज्ञोपवीतिने कौपीनकटिसूत्रविराजिताय श्रीवीर रामचन्द्र मनोभिलषिताय लङ्कादिदहनकारणाय घनकुलगिरिवज्रदण्डाय अक्षकुमारसंहारकारणाय ॐ यं ॐ नमो भगवते रामदूताय फट् स्वाहा। ॐ ऐं ह्रीं ह्रौं हनुमते सीतारामदूताय सहस्रमुख राजविध्वंसकाय अंजनी गर्भसंभूताय शाकिनी डाकिनी विध्वंसनाय किलिकिलि चूचूकारेण विभीषणाय वीरहनुमद्देवाय ॐ ह्रीं श्रीं ह्रौं ह्रां फट् स्वाहा। ॐ श्री वीरहनुमते हौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं फट् स्वाहा। ॐ ह्रां श्री वीरहनुमते ह्रौं हूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रैं हूं फट् स्वाहा। ॐ ह्रां पूर्वमुखे वानरमुख हनुमते लं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ आग्नेयमुखे मत्स्यमुख हनुमते रं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ दक्षिणमुखे कूर्ममुख हनुमते मम सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ नैऋतिमुखे वराहमुख हनुमते क्षं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ पश्चिममुखे नारसिंहमुख हनुमते वं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ वायव्यमुखे गरुडमुख हनुमते यं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ उत्तरमुखे शरभमुख हनुमते सं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ ईशानमुखे वृषभमुख हनुमते हूं आं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ ऊर्ध्वमुखे ज्वालामुख हनुमते आं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ अधोमुखे मार्जारमुख हनुमते ह्रीं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ सर्वत्र जगन्मुखे हनुमते स्फ्रूं सकलशत्रुसंहारकाय हुं फट् स्वाहा। ॐ श्री सीताराम पादुकाधराय महावीराय वायुपुत्राय कनिष्ठाय ब्रह्मनिष्ठाय एकादशरुद्रमूर्तये महाबलपराक्रमाय भानुमण्डलग्रसनग्रहाय चतुर्मुखवरप्रसादाय महाभयरक्षकाय यं हौं ॐ हस्फे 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 श्रीवीर हनुमते नमः। एकादशवीर हनुमन् मां रक्ष रक्ष, शान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु, महारोग्यं कुरु कुरु, अभयं कुरु कुरु, अविघ्नं कुरु कुरु, महाविजयं कुरु कुरु, सौभाग्यं कुरु कुरु, सर्वत्र विजयं कुरु कुरु, महालक्ष्मीं देहि हुं फट् स्वाहा। इत्येतत् कवचं दिव्यं शिवेन परिकीर्तितं यः पठेत् प्रयतो भूत्वा सर्वान् कामान् वाप्नुयात्। द्विकालमेककालं वा त्रिवारं यः पठेन्नरः रोगान् पुनः क्षणात् जित्वा स पुमान् लभते श्रियं। मध्याह्ने च जले स्थित्वा चतुर्वारं पठेद्यदि क्षयापस्मारकुष्ठादि तापत्रयनिवारणं। यः पठेत् कवचं दिव्यं हनुमध्यानतत्परः त्रिः सकृद्वा यथा ज्ञानं सोऽपि पुण्यवतां वरः। देवमभ्यर्च विधिवत् पुरश्चर्यां समारभेत्। 1100 जाप्यं दशांशहवनादिकं यः करोति नरो भक्त्या कवचस्य समादरं ततः सिद्धिर्भवेत् तस्य परिचर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रे प्रजायते। ब्रह्महत्यादिपापेभ्यो मुच्यते नात्र संशयः। श्री एकादशमुखी हनुमत् देवार्पणमस्तु। ॐ ध्यायेद्रणे हनुमन्तम् एकादशमुखाम्बुजं ध्यायेत्तं रावणोपेतं दशबाहुं त्रिलोचनं हाहाकारैः सदर्पैश्च कम्पयन्तं जगत्त्रयं ब्रह्मादिवन्दितं देवं कपिकोटिसमन्वितम्। एवं ध्यात्वा जपेद्देवी कवचं परमाद्भुतं। दिग्बन्धाः ॐ इन्द्रदिग्भागे गजारूढ हनुमते ब्रह्मास्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अग्निदिग्भागे मेषारूढ हनुमते अस्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ यमदिग्भागे महिषारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ निरृतिदिग्भागे नरारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वरुणदिग्भागे मकरारूढ हनुमते प्राणशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वायुदिग्भागे मृगारूढ हनुमते अंकुशशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ कुबेरदिग्भागे अश्वारूढ हनुमते गदाशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ ईशानदिग्भागे राक्षसारूढ हनुमते पर्वतशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अन्तरिक्षदिग्भागे वर्तुल हनुमते मुद्गरशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ भूमिदिग्भागे वृश्चिकारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वज्रमण्डले हंसारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। मालामन्त्रः ॐ ह्रीं ईं यं प्रचण्डपराक्रमाय एकादशमुख हनुमते हंसयतिबन्ध मतिबन्ध वाग्बन्ध भैरुण्डबन्ध भूतबन्ध प्रेतबन्ध पिशाचबन्ध ज्वरबन्ध शूलबन्ध सर्वदेवताबन्ध रागबन्ध मुखबन्ध राजसभाबन्ध घोरवीरप्रताप रौद्रभीषण हनुमद्वज्रद्रंष्टाननाय वज्रकुण्डल कौपीन तुलसीवन मालाधराय सर्वग्रहोच्चाटनोच्चाटनाय ब्रह्मराक्षसमूहोच्चाटनाय ज्वरसमूहोच्चाटनाय राजसमूहोच्चाटनाय चौरसमूहोच्चाटनाय शत्रुसमूहोच्चाटनाय दुष्टसमूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वीरहनुमते नमः। ॐ नमो भगवते वीरहनुमते पीताम्बरधराय कर्णकुण्डलाद्या भरणालङ्कृतभूषणाय किरीटबिल्ववन मालाविभूषिताय कनकयज्ञोपवीतिने कौपीनकटिसूत्रविराजिताय श्रीवीर रामचन्द्र मनोभिलषिताय। लङ्कादिदहनकारणाय घनकुलगिरिवज्रदण्डाय अक्षकुमारसंहारकारणाय ॐ यं ॐ नमो भगवते रामदूताय फट् स्वाहा। ॐ ऐं ह्रीं ह्रौं हनुमते सीतारामदूताय सहस्रमुख राजविध्वंसकाय अंजनी गर्भसंभूताय शाकिनी डाकिनी विध्वंसनाय किलिकिलि चूचूकारेण विभीषणाय वीरहनुमद्देवाय ॐ ह्रीं श्रीं ह्रौं ह्रां फट् स्वाहा। ॐ श्री वीरहनुमते हौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं फट् स्वाहा। ॐ ह्रां श्री वीरहनुमते ह्रौं हूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रैं हूं फट् स्वाहा। ॐ ह्रां पूर्वमुखे वानरमुख हनुमते लं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ आग्नेयमुखे मत्स्यमुख हनुमते रं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ दक्षिणमुखे कूर्ममुख हनुमते मम सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ नैऋतिमुखे वराहमुख हनुमते क्षं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ पश्चिममुखे नारसिंहमुख हनुमते वं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ वायव्यमुखे गरुडमुख हनुमते यं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ उत्तरमुखे शरभमुख हनुमते सं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ईशानमुखे वृषभमुख हनुमते हूं आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ऊर्ध्वमुखे ज्वालामुख हनुमते आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ अधोमुखे मार्जारमुख हनुमते ह्रीं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ सर्वत्र जगन्मुखे हनुमते स्फ्रूं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ श्री सीताराम पादुकाधराय महावीराय वायुपुत्राय कनिष्ठाय ब्रह्मनिष्ठाय एकादशरुद्रमूर्तये महाबलपराक्रमाय भानुमण्डलग्रसनग्रहाय चतुर्मुखवरप्रसादाय महाभयरक्षकाय यं हौं ॐ हस्फे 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 श्रीवीरहनुमते नमः। एकादशवीर हनुमन् मां रक्ष रक्ष, शान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु, महारोग्यं कुरु कुरु, अभयं कुरु कुरु, अविघ्नं कुरु कुरु, महाविजयं कुरु कुरु, सौभाग्यं कुरु कुरु, सर्वत्र विजयं कुरु कुरु, महालक्ष्मीं देहि हूं फट् स्वाहा। इत्येतत् कवचं दिव्यं शिवेन परिकीर्तितं, यः पठेत् प्रयतो भूत्वा सर्वान् कामान् वाप्नुयात्। द्विकालमेककालं वा त्रिवारं यः पठेन्नरः, रोगान् पुनः क्षणात् जित्वा स पुमान् लभते श्रियं। मध्याह्ने च जले स्थित्वा चतुर्वारं पठेद्यदि, क्षयापस्मारकुष्ठादि तापत्रयनिवारणं। यः पठेत् कवचं दिव्यं हनुमध्यानतत्परः, त्रिः सकृद्वा यथा ज्ञानं सोऽपि पुण्यवतां वरः। देवमभ्यर्च विधिवत् पुरश्चर्यां समारभेत्। 1100 जाप्यं दशांशहवनादिकं, यः करोति नरो भक्त्या कवचस्य समादरं, ततः सिद्धिर्भवेत् तस्य। परिचर्याविधानतः गद्यपद्यमयी वाणी तस्य वक्त्रे प्रजायते। ब्रह्महत्यादिपापेभ्यो मुच्यते नात्र संशयः। श्री एकादशमुखी हनुमत् देवार्पणमस्तु। ॐ ध्यायेद्रणे हनुमन्तम् एकादशमुखाम्बुजं ध्यायेत्तं रावणोपेतं दशबाहुं त्रिलोचनं हाहाकारैः सदर्पैश्च कम्पयन्तं जगत्त्रयं ब्रह्मादिवन्दितं देवं कपिकोटिसमन्वितम्। एवं ध्यात्वा जपेद्देवी कवचं परमाद्भुतं। दिग्बन्धाः ॐ इन्द्रदिग्भागे गजारूढ हनुमते ब्रह्मास्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अग्निदिग्भागे मेषारूढ हनुमते अस्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ यमदिग्भागे महिषारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ निरृतिदिग्भागे नरारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वरुणदिग्भागे मकरारूढ हनुमते प्राणशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वायुदिग्भागे मृगारूढ हनुमते अंकुशशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ कुबेरदिग्भागे अश्वारूढ हनुमते गदाशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ ईशानदिग्भागे राक्षसारूढ हनुमते पर्वतशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अन्तरिक्षदिग्भागे वर्तुल हनुमते मुद्गरशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ भूमिदिग्भागे वृश्चिकारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वज्रमण्डले हंसारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। मालामन्त्रः ॐ ह्रीं ईं यं प्रचण्डपराक्रमाय एकादशमुख हनुमते हंसयतिबन्ध मतिबन्ध वाग्बन्ध भैरुण्डबन्ध भूतबन्ध प्रेतबन्ध पिशाचबन्ध ज्वरबन्ध शूलबन्ध सर्वदेवताबन्ध रागबन्ध मुखबन्ध राजसभाबन्ध घोरवीरप्रताप रौद्रभीषण हनुमद्वज्रद्रंष्टाननाय। वज्रकुण्डल कौपीन तुलसीवन मालाधराय सर्वग्रहोच्चाटनोच्चाटनाय ब्रह्मराक्षसमूहोच्चाटनाय ज्वरसमूहोच्चाटनाय राजसमूहोच्चाटनाय चौरसमूहोच्चाटनाय शत्रुसमूहोच्चाटनाय दुष्टसमूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वीरहनुमते नमः। ॐ नमो भगवते वीरहनुमते पीताम्बरधराय कर्णकुण्डलाद्या भरणालङ्कृतभूषणाय किरीटबिल्ववन मालाविभूषिताय कनकयज्ञोपवीतिने कौपीनकटिसूत्रविराजिताय श्रीवीर रामचन्द्र मनोभिलषिताय लङ्कादिदहनकारणाय घनकुलगिरिवज्रदण्डाय अक्षकुमारसंहारकारणाय ॐ यं ॐ नमो भगवते रामदूताय फट् स्वाहा। ॐ ऐं ह्रीं ह्रौं हनुमते सीतारामदूताय सहस्रमुख राजविध्वंसकाय अंजनी गर्भसंभूताय शाकिनी डाकिनी विध्वंसनाय किलिकिलि चूचूकारेण विभीषणाय वीरहनुमद्देवाय ॐ ह्रीं श्रीं ह्रौं ह्रां फट् स्वाहा। ॐ श्री वीरहनुमते हौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं फट् स्वाहा। ॐ ह्रां श्री वीरहनुमते ह्रौं हूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रैं हूं फट् स्वाहा। ॐ ह्रां पूर्वमुखे वानरमुख हनुमते लं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ आग्नेयमुखे मत्स्यमुख हनुमते रं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ दक्षिणमुखे कूर्ममुख हनुमते मम सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ नैऋतिमुखे वराहमुख हनुमते क्षं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ पश्चिममुखे नारसिंहमुख हनुमते वं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ वायव्यमुखे गरुडमुख हनुमते यं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ उत्तरमुखे शरभमुख हनुमते सं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ईशानमुखे वृषभमुख हनुमते हूं आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ऊर्ध्वमुखे ज्वालामुख हनुमते आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ अधोमुखे मार्जारमुख हनुमते ह्रीं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ सर्वत्र जगन्मुखे हनुमते स्फ्रूं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ श्री सीताराम पादुकाधराय महावीराय वायुपुत्राय कनिष्ठाय ब्रह्मनिष्ठाय एकादशरुद्रमूर्तये महाबलपराक्रमाय भानुमण्डलग्रसनग्रहाय चतुर्मुखवरप्रसादाय महाभयरक्षकाय यं हौं ॐ हस्फे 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 श्रीवीर हनुमते नमः। एकादशवीर हनुमन् मां रक्ष रक्ष, शान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु, महारोग्यं कुरु कुरु, अभयं कुरु कुरु, अविघ्नं कुरु कुरु, महाविजयं कुरु कुरु, सौभाग्यं कुरु कुरु, सर्वत्र विजयं कुरु कुरु, महालक्ष्मीं देहि। हूं फट् स्वाहा। इत्येतत् कवचं दिव्यं शिवेन परिकीर्तितं। यः पठेत् प्रयतो भूत्वा सर्वान् कामान् वाप्नुयात्। द्विकालमेककालं वा त्रिवारं यः पठेन्नरः रोगान् पुनः क्षणात् जित्वा स पुमान् लभते श्रियं। मध्याह्ने च जले स्थित्वा चतुर्वारं पठेद्यदि क्षयापस्मारकुष्ठादि तापत्रयनिवारणं। यः पठेत् कवचं दिव्यं हनुमध्यानतत्परः त्रिः सकृद्वा यथा ज्ञानं सोऽपि पुण्यवतां वरः। देवमभ्यर्च विधिवत् पुरश्चर्यां समारभेत्। 1100 जाप्यं दशांशहवनादिकं यः करोति नरो भक्त्या कवचस्य समादरं ततः सिद्धिर्भवेत् तस्य परिचर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रे प्रजायते। ब्रह्महत्यादिपापेभ्यो मुच्यते नात्र संशयः। श्री एकादशमुखी हनुमत् देवार्पणमस्तु। ॐ ध्यायेद्रणे हनुमन्तम् एकादशमुखाम्बुजं ध्यायेत्तं रावणोपेतं दशबाहुं त्रिलोचनं हाहाकारैः सदर्पैश्च कम्पयन्तं जगत्त्रयं ब्रह्मादिवन्दितं देवं कपिकोटिसमन्वितं। एवं ध्यात्वा जपेद्देवी कवचं परमाद्भुतं। दिग्बन्धाः ॐ इन्द्रदिग्भागे गजारूढ हनुमते ब्रह्मास्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अग्निदिग्भागे मेषारूढ हनुमते अस्त्रशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ यमदिग्भागे महिषारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ निरृतिदिग्भागे नरारूढ हनुमते खड्गशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वरुणदिग्भागे मकरारूढ हनुमते प्राणशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वायुदिग्भागे मृगारूढ हनुमते अंकुशशक्तिसहिताय चौरव्याघ्रपिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ कुबेरदिग्भागे अश्वारूढ हनुमते गदाशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ ईशानदिग्भागे राक्षसारूढ हनुमते पर्वतशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ अन्तरिक्षदिग्भागे वर्तुल हनुमते मुद्गरशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ भूमिदिग्भागे वृश्चिकारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वज्रमण्डले हंसारूढ हनुमते वज्रशक्तिसहिताय चौरव्याघ्र पिशाच ब्रह्मराक्षस शाकिनी डाकिनी वेताल समूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। मालामन्त्रः ॐ ह्रीं ईं यं प्रचण्डपराक्रमाय एकादशमुख हनुमते हंसयतिबन्ध मतिबन्ध वाग्बन्ध भैरुण्डबन्ध भूतबन्ध प्रेतबन्ध पिशाचबन्ध ज्वरबन्ध शूलबन्ध सर्वदेवताबन्ध रागबन्ध मुखबन्ध राजसभाबन्ध घोरवीरप्रताप रौद्रभीषण हनुमद्वज्रद्रंष्टाननाय वज्रकुण्डल कौपीन तुलसीवन मालाधराय सर्वग्रहोच्चाटनोच्चाटनाय ब्रह्मराक्षसमूहोच्चाटनाय ज्वरसमूहोच्चाटनाय राजसमूहोच्चाटनाय चौरसमूहोच्चाटनाय शत्रुसमूहोच्चाटनाय दुष्टसमूहोच्चाटनाय मां रक्ष रक्ष स्वाहा। ॐ वीरहनुमते नमः। ॐ नमो भगवते वीरहनुमते पीताम्बरधराय कर्णकुण्डलाद्या भरणालङ्कृतभूषणाय किरीटबिल्ववन मालाविभूषिताय कनकयज्ञोपवीतिने कौपीनकटिसूत्रविराजिताय श्रीवीर रामचन्द्र मनोभिलषिताय लङ्कादिदहनकारणाय घनकुलगिरिवज्रदण्डाय अक्षकुमारसंहारकारणाय ॐ यं ॐ नमो भगवते रामदूताय फट् स्वाहा। ॐ ऐं ह्रीं ह्रौं हनुमते सीतारामदूताय सहस्रमुख राजविध्वंसकाय अञ्जनी गर्भसम्भूताय शाकिनी डाकिनी विध्वंसनाय किलिकिलि चूचूकारेण विभीषणाय वीरहनुमद्देवाय ॐ ह्रीं श्रीं ह्रौं ह्रां फट् स्वाहा। ॐ श्री वीरहनुमते हौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रौं ह्रूं फट् स्वाहा। ॐ श्री वीरहनुमते स्फ्रूं फट् स्वाहा। ॐ ह्रां श्री वीरहनुमते ह्रौं हूं फट् स्वाहा। ॐ श्री वीरहनुमते ह्रैं हूं फट् स्वाहा। ॐ ह्रां पूर्वमुखे वानरमुख हनुमते लं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ आग्नेयमुखे मत्स्यमुख हनुमते रं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ दक्षिणमुखे कूर्ममुख हनुमते मम सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ नैऋतिमुखे वराहमुख हनुमते क्षं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ पश्चिममुखे नारसिंहमुख हनुमते वं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ वायव्यमुखे गरुडमुख हनुमते यं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ उत्तरमुखे शरभमुख हनुमते सं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ईशानमुखे वृषभमुख हनुमते हूं आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ ऊर्ध्वमुखे ज्वालामुख हनुमते आं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ अधोमुखे मार्जारमुख हनुमते ह्रीं सकलशत्रुसंहारकाय हूं फट् स्वाहा। ॐ सर्वत्र जगन्मुखे हनुमते स्फ्रूं सकलशत्रु संहारकाय हुं फट् स्वाहा। ॐ श्री सीताराम पादुकाधराय महावीराय वायुपुत्राय कनिष्ठाय ब्रह्मनिष्ठाय एकादशरुद्रमूर्तये महाबलपराक्रमाय भानुमण्डलग्रसनग्रहाय चतुर्मुखवरप्रसादाय महाभयरक्षकाय यं हौं ॐ हस्फे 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 श्रीवीर हनुमते नमः। एकादशवीर हनुमन् मां रक्ष रक्ष, शान्तिं कुरु कुरु, तुष्टिं कुरु कुरु, पुष्टिं कुरु कुरु, महारोग्यं कुरु कुरु, अभयं कुरु कुरु, अविघ्नं कुरु कुरु, महाविजयं कुरु कुरु, सौभाग्यं कुरु कुरु, सर्वत्र विजयं कुरु कुरु, महालक्ष्मीं देहि हुं फट् स्वाहा। इत्येतत् कवचं दिव्यं शिवेन परिकीर्तितं, यः पठेत् प्रयतो भूत्वा सर्वान् कामान् वाप्नुयात्। द्विकालमेककालं वा त्रिवारं यः पठेन्नरः, रोगान् पुनः क्षणात् जित्वा स पुमान् लभते श्रियं। मध्याह्ने च जले स्थित्वा चतुर्वारं पठेद्यदि क्षयापस्मारकुष्ठादि तापत्रयनिवारणं। यः पठेत् कवचं दिव्यं हनुमध्यानतत्परः, त्रिः सकृद्वा यथा ज्ञानं सोऽपि पुण्यवतां वरः। देवमभ्यर्च विधिवत् पुरश्चर्यां समारभेत्। 1100 जाप्यं दशांशहवनादिकं यः करोति नरो भक्त्या कवचस्य समादरं, ततः सिद्धिर्भवेत् तस्य परिचर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रे प्रजायते, ब्रह्महत्यादिपापेभ्यो मुच्यते नात्र संशयः। श्री एकादशमुखी हनुमत् देवार्पणमस्तु।